बृंहराजर्षिरत्नाढ्यां वंदे भारतमातरम्। नमः सभायै, नमः सभाध्यक्षेभ्यः। इदानीमेव प्रवचने श्रुतवन्तः वयं भारतदेशस्य आत्मा संस्कृतमिति। भारतदेशस्य एकतायाः मूलभूताः शक्तयः सन्ति धर्मः, धर्मस्य प्रमाणभूताः वेदाः, अनन्तरं देवताश्च शिवः, रामः, कृष्णः, अम्बा। इमा एव सूक्ष्मशक्तयः भारतदेशस्य एकतां निर्धारयन्ति इति अत्र कोऽपि न संशयः। तत्र मुख्यतया अस्ति संस्कृतभाषा। वयं जानीमः वा न जानीमः वा, ज्ञानेन वा अज्ञानेन वा, बहुवाक्यानि संस्कृतभाषातः एव उद्धृत्य सर्वासु भाषासु अस्मिन् भारते वयं तेषामेव वाक्यानां प्रयोगं कुर्मः। कन्नडे वा, तमिळ् भाषा मध्ये वा, तेलुगु भाषा मध्ये वा, मराठी भाषा मध्ये वा संस्कृतवाक्यानि बहूनि सन्ति। तस्मात् संस्कृतं सर्वासां भाषाणाम् अत्र भारतदेशे माता भवितुमर्हति। न केवलं भारतदेशे, श्रीलङ्कायामपि, एवं थाईलैंड मध्ये अपि, एवं इंडोनेशिया मध्ये अपि संस्कृतभाषा सर्वासां भाषाणाम् अनेन कारणेन माता भवितुमर्हति। अनेनैव कारणेन संस्कृतभाषा भारतदेशस्य एकतां स्थापयति। एकता स्थापनेनैव संस्कृतभाषा भारतस्य आत्मा भवितुमर्हति। संस्कृत भारतमात्रोः भेदः नास्ति। उदाहरणं दास्यामि एकतायाः। आदिशंकर भगवत्पादाः केरलीयाः। तेषां ग्रन्थानां विवरणं दीयते वाचस्पतिमिश्रैः। वाचस्पतिमिश्राः नेपालीयाः। वाचस्पतिमिश्रपादाः नेपालीयाः कथं केरलीयस्थ आदिशंकर भाष्यस्य विवरणं कुर्वन्ति? एकमेव कारणं, संस्कृतम्। आदिशंकर भगवत्पादाः मलयाळे लिखन्ति चेत् वाचस्पतिमिश्राणां विवरणं सहस्रसंवत्सरपूर्वं न लब्धमेव भवति। संस्कृतं नेपाळेपि आसीत्, संस्कृतं केरळेपि आसीत्, इदानीमपि अस्ति इति कारणेनैव केरळदेशस्थ शंकर भगवत्पादानां ग्रन्थानां कृते विवरणं नेपालदेशीयस्तैः अभवत् इति पश्यामः। एकता, भारतदेशस्य एकता संस्कृतेन साध्यते। तदपि एकं कारणम् अम्बेडकर महोदयेन संस्कृतभाषा राष्ट्रभाषा भवितुमर्हति इति अनेनापि कारणेन चिन्तितम्। संस्कृतेन गौरवं वर्धते इति स्वामी विवेकानंद महोदयैः उच्यते। संस्कृतेन संस्कृतिर्वर्धते इति वयम् अस्माकं प्रत्यक्ष प्रमाणेन अस्माभिः अनुभूयते। एतादृश संस्कृतं केचन पाश्चात्याः मृतभाषा इति वदन्ति। मृतभाषा इति वदन्ति इति वयं दुःखिताः स्मः, किन्तु एतदपि विचारणीयम्। अत्र मृतभाषा भवति वा न वा इति। कारणं तु इंग्लिश शोधन विषये कश्चित् विद्यार्थी महाविद्यालयं प्रति गच्छति चेत् सः वदति चेत् शेक्स्पियर विषये विचारं कर्तुम् इच्छामि इति।
अध्यापकः अथवा गैड् PhD गैड् सः वदति मा कुरु इति। कारणं बहूनि शोधनानि शेक्स्पियर् विषये प्रचलितानि। इदानीम् आधुनिककाल कवीन् उद्धृत्य अथवा अस्मत्कालीन कांटेम्पररी अस्मत्कालीन कवीन् उद्धृत्य ग्रंथकारान् उद्धृत्य तेषां विषये संशोधनं कुरु इति गैड् वदति। एवमेव अस्ति इंग्लिश भाषायां। किन्तु संस्कृते मया श्रुतं संस्कृत महाविद्यालयं गत्वा एकः कश्चित् विद्यार्थी अवदत् अहम् आधुनिककाले ग्रंथकाराणां विषये संशोधनं कर्तुम् इच्छामि इति। तदा गैड् अवदत् आधुनिककाले मा कुरु, ते तु अर्वाचीनाः, प्राचीनकाल कवि विषये करोतु इति सः अवदत्। अत्र वयं भेदं पश्यामः। एवमेव विद्वत्सदसि अपि विदुषां सभायां तत्र शास्त्रविचारः प्रावर्तते। तत्र अहं गतवान्। विचारमध्ये सभाध्यक्षेण उक्तं मिथ्याज्ञानस्य उदाहरणम् अपृच्छत् सभाध्यक्षः। तदर्थं मया एकम् उदाहरणं दत्तं। तत्र मीमांसा विषये विचारः अभवत्। केवलं ज्ञानेन न प्रयोजनं, कर्मणा एव प्रयोजनं भवति। ज्ञानेन किं प्रयोजनम् अस्ति? काश्याम् एकः राजा आसीत् इति ज्ञानं। काशीराजस्य नाम, तन्नाम्ना किं प्रयोजनम् इति मीमांसकाः पृच्छन्ति। ज्ञानेनापि प्रयोजनं भवितुमर्हति इत्यस्य उदाहरणं दीयताम् इत्यपृच्छत् सभाध्यक्षः। मया उदाहरणं दत्तं। मम वाहने एव कार्यानं बद्धं वा न बद्धं वा, कार्यानस्य कपाटं बद्धं वा न बद्धं वा इति न ज्ञातवान्। तदर्थं चिन्तितवान्। तस्मिन् समये बद्धमेव इति मम चालकः कुञ्चिकां प्रदर्श्य वदति। तेन ज्ञानेन मम स्ट्रेस्, मम क्लेशस्य न्यूनताम् अनुभवामि। इदमेकम् उदाहरणम् इति मया उक्तम्। किन्तु सभाध्यक्षः उवाच, न एतद् उदाहरणं न दातव्यम्। शास्त्रे यत् उदाहरणम् अस्ति तदेव उदाहरणं दातव्यं। तत्र एकं स्तम्भं दृष्ट्वा भूतम् इति ज्ञानेन भीतिः भवेत्। स्तम्भस्य स्तम्भतां ज्ञात्वा एव भयव्यपोहनं भवेत् इति इदम् उदाहरणं प्राचीनैः दीयते। तदेव उदाहरणं विद्वत्सभासु दातव्यमिति। एवं पुनः पुनः पिष्टपेषणमिव तदेव पुनः पुनः कुर्वन्तः। इंग्लिश भाषायाम् अडाप्टबिलिटी इति एकं वाक्यमस्ति। संस्कृते किं वदन्ति इति न जानामि। अडाप्टबिलिटी स्वीकरणम् इति वक्तुं शक्यते। स्वस्वरूप अपरित्यागेन स्वस्वरूप योगदानाय बाह्यवस्तु ग्रहणम्। समञ्जन साधनम् अनुकूलनम् इति एवल्यूशन् थियरी मध्ये आगच्छति। स्वस्वरूप अपरित्यागेन स्वस्वरूप शक्ति वृद्ध्यर्थं बाह्यवस्तु ग्रहणम्। अडाप्टबिलिटी इत्यस्य डेफिनेशन् एवं भवति। तादृश अडाप्टबिलिटी अस्माकं संस्कृतभारत्या भवितुमर्हति वा संस्कृतवृद्ध्यर्थम् इति चिन्तनीयं भवति। संस्कृतभारती मध्ये अस्माकं विश्वासः एवं भवति। संस्कृतं पूर्वकाले एव
द्विसहस्र संवत्सर पूर्वमेव अत्र भारतदेशे मृतप्रायम् अभवत्। कदा प्राकृतस्य अपभ्रंशस्य पालिभाषायाः अत्यन्तवृद्ध्या मृतप्राया अभवत्। तस्मिन् काले गुप्ताः आगताः। गुप्तानां साम्राज्येन पुनः संस्कृतस्य रिसरेक्शन्, संस्कृतस्य पुनर्जीवनम् अभवत्। एवम् अनन्तरम् अस्मिन् भारते देशे पुनः संस्कृतं मृतप्रायम् अभवत्। तत्समये विजयनगर साम्राज्यम् अभवत्। विजयनगर साम्राज्येन संस्कृतस्य पुनर्जीवनम् अभवत्। इदानीम् अपि चिन्त्यते, इदानीं ब्रिटिश् द्वारा संस्कृतं मृतप्रायं भवति चेत् संस्कृतस्य पुनर्जीवनम्, उज्जीवनम्, उद्धारणं संघस्थानेन तदाधारेण तदनु संस्कृतभारत्या इदानीं यत् राजकीय शासनं प्रचलति तद्द्वारा वा संस्कृतस्य पुनर्जीवनं भवितुमर्हति वा इति चिन्तनम् अस्ति। तस्मात् संस्कृतभारत्याम् एवं विश्वासः अस्ति पुनर्जीवनं संस्कृतस्य भवतु इति। संस्कृतिवृद्ध्यर्थं, भारतराष्ट्रस्य एकतावृद्ध्यर्थं, तदनन्तरं संस्कृतशास्त्रगत तत्त्वानां दर्शनानां वृद्ध्यर्थं, तदाधार श्रेयो भूयात् सकलजनानां सर्वेषां शान्तिर्भवतु इति सर्वलोक शान्ति इच्छावृद्ध्यर्थं संस्कृतस्य वृद्धिर्भवतु इति प्रार्थयामः। धन्यवादः। धन्यवाद।